Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yoga, Shlokas 23 and 24. Nainam chindanti shastrani, nainam dahati pavakaha, nachainam kledayantyaapaha, nashoshayati marutaha. Achedyo yamadahyoyam अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्ताणुः अचलोऽयं सनातनः नैनं छिन्दन्ति शस्त्राणि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः न शोषयति मारुतः अच्छेद्यो यमदाह्योऽयम् अच्छेद्यो यमदाह्योऽयम् अक्लेद्यो शोष्य एव च अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अचलोऽयं सनातनः हरिः ओम्।